श्रीनवग्रह पीडाहर स्तोत्र ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थान संभूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थान संभूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहरता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य संपूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थान संभूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थान संभूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहरता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य संपूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थान संभूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थान संभूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहरता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः
सदा लोकहिते रतः अनेक शिष्य संपूर्णः पीडां हरतु मे गुरुः दैत्य मंत्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेक शिष्य संपूर्णः पीडां हरतु मे गुरुः दैत्य मंत्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेक शिष्य संपूर्णः पीडां हरतु मे गुरुः दैत्य मंत्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो
लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहरता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य सम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहरता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य सम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहरता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य सम्पूर्णः
पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां
पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः
प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः
सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः
सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां
पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकुदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य सम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णेश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी।